आदित्यहृदयस्तोत्रम् ॐ अस्य श्री आदित्यहृदयस्तोत्रमन्त्रस्य अगत्स्य ऋषिः अनुष्टुप् छन्दः श्री आदित्यहृदयभूतो भगवान् ब्रह्मादेवता निरस्ताशेषविघ्नतया ब्रह्मविद्यासिद्धौ सर्वत्र जयसिद्धौ च विनियोगः ॐ अगत्स्य ऋषये नमः अनुष्टुप् छन्दसे नमः आदित्यहृदयभूतब्रह्मदेवतायै नमः ॐ बीजाय नमः ॐ रश्मिमते शक्तये नमः ॐ तत्सवितुरित्यादिगायत्रिकीलकाय नमः ॐ रश्मिमते अङ्गुष्ठाभ्यां नमः ॐ समुद्यते तर्जनीभ्यां नमः ॐ देवासुरनमस्कृताय मध्यमाभ्यां नमः ॐ विवस्वते अनामिकाभ्यां नमः ॐ भास्कराय कनिष्ठिकाभ्यां नमः ॐ भुवनेश्वराय करतलकरपृष्ठाभ्यां नमः ॐ रश्मिमते हृदयाय नमः ॐ समुद्यते शिरसे स्वाहा ॐ देवासुरनमस्कृताय शिखायै वषट् ॐ विवस्वते कवचाय हुम् ॐ भास्कराय नेत्रत्रयाय वौषट् ॐ भुवनेश्वराय अस्त्राय फट् ॐ भूर्भुवस्वः तत्सवितुर्वरिण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्वः तत्सवितुर्वरिण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्वः तत्सवितुर्वरिण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य द्रष्टुम् अभ्यागतो रणम् उपगम्य ब्रवीद रामम् अगत्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानरीन् वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रश्मनम् आयुर्वर्धनम् उत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मकोह्येषु तेजस्वीरश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यश्विनौ मरुतो मनुः वायुर्वह्निः प्रजः प्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषागभस्तिमान् सुवर्णसद्रशोभानुः हिरण्यरेतादिभाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मत्नः शम्भुस्त्वष्टा मार्तण्डको अंशुमान् हिरण्यगर्भः शिशिरस्तप्नो अहस्करो रविः अग्निगर्भो अदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुसामपारगः घनवृष्टिरपाम्मित्रो विन्ध्यवीथिप्लवङ्गमः आतपीमण्डली मृत्युः पिङ्गलः सर्वतापनः
कविर्विश्वो महातेज रक्त सर्वभवोद्भव नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तुते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचंडाय नमोस्तुते ब्रह्मेशानच्युतेशाय सूर्याय आदित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामिकराभाय हरये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येषु वैभूतं तदेव सृजति प्रभुः पायत्येषु तपत्येषु वर्षत्येषु गभस्तिभिः एषु सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परं प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसिदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततो अगत्स्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको अभवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जत्वेदं परं हर्षम् अवाप्तवान् त्रिराचम्यशुचिर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागमत् सर्वयत्नेन महता वृतस्तस्य वधे अभवत् अथ रविरवदन् निरीक्ष्य रामं मुदितमनः परमं प्रहृष्यमाणः निशिचर्पति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति ॐ इति श्रीवाल्मीकिये रामायणे युद्धकाण्डे अगत्यप्रोक्तम् आदित्यहृदयस्तोत्रम् सम्पूर्णम्।